ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಮಾರ್ಗಶೀರ್ಷ ಮಾಸದ ಕೃಷ್ಣ ಪಕ್ಷದ ಏಕಾದಶಿ ತಿಥಿಯಂದು ಬರುವ ಏಕಾದಶಿಯನ್ನು ಸಫಲಾ ಏಕಾದಶಿ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ. ಇವತ್ತು ಸಫಲಾ ಏಕಾದಶಿ. ಈ ಏಕಾದಶಿಯಂದು ನಾವು ಶ್ರೀ ಅನಂತ ಪದ್ಮನಾಭ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ, ಸಂಜೆ ಹಾಗೂ ನಾಳೆ ಬೆಳಿಗ್ಗೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಹಣಕಾಸಿನ ವಿಷಯದಲ್ಲಿ ಸಫಲತೆ ದೊರೆಯುತ್ತದೆ. ಮಾಡುವ ಎಲ್ಲಾ ಕೆಲಸದಲ್ಲೂ ಗೆಲುವು ಸಿಗುತ್ತದೆ. ಲಕ್ಷ್ಮೀ ತಾಯಿ ಮತ್ತು ಶ್ರೀ ವಿಷ್ಣು ದೇವರ ಅಪಾರ ಆಶೀರ್ವಾದ ದೊರೆಯುತ್ತದೆ. ಸುಖ, ಸಂತೋಷ ಮತ್ತು ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಮನಸ್ಸಿನ ಕಲ್ಮಶಗಳು ನಾಶವಾಗಿ ಮನಸ್ಸು ಶುದ್ಧವಾಗುತ್ತದೆ. ಈ ಸಂಸಾರದ ಎಲ್ಲಾ ಸುಖವನ್ನು ಅನುಭವಿಸುವ ಸೌಭಾಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಸಮಸ್ತ ಸನ್ಮಂಗಳ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ ಮತ್ತು ಮೋಕ್ಷವು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಈ ಏಕಾದಶಿ ವ್ರತಾಚರಣೆಯನ್ನು ಮಾಡಿದರೆ ಮೋಕ್ಷ ಹೇಗೆ ಸಿಗುತ್ತದೆ ಎಂದು ತಿಳಿದುಕೊಳ್ಳೋಣ. ಏಕಾದಶಿ ವ್ರತವನ್ನು ಆಚರಿಸಿ ಮಂತ್ರಗಳನ್ನು ಕೇಳಿದಾಗ ಭಕ್ತರ ಮನಸ್ಸು ಮತ್ತು ಮೆದುಳಿನ ಎಲ್ಲಾ ದೋಷಗಳು ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಮನಸ್ಸು ಮತ್ತು ಬುದ್ಧಿ ಶುದ್ಧವಾಗುತ್ತದೆ. ಆನಂತರ ಭಕ್ತರಿಗೆ ಸಮ್ಯಕ್ ಜ್ಞಾನ ಅಂದರೆ ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಪವಿತ್ರವಾದ ವೈಕುಂಠವನ್ನು ಪ್ರವೇಶಿಸಲು ಏನೇನು ಮಾಡಬೇಕೋ ಅವರು ಅದನ್ನೆಲ್ಲ ಮಾಡುತ್ತಾರೆ. ಈ ರೀತಿ ಭಕ್ತರು ವೈಕುಂಠವನ್ನು ಪ್ರವೇಶಿಸಿ ಜನ್ಮ ಮರಣ ಚಕ್ರದಿಂದ ಮೋಕ್ಷವನ್ನು ಪಡೆದುಕೊಳ್ಳುತ್ತಾರೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಸೂರ್ಯದೇವರ ರಥದ 7 ಕುದುರೆಗಳು ಏನನ್ನು ಪ್ರತಿನಿಧಿಸುತ್ತವೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ D7 ಬಣ್ಣಗಳನ್ನು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮಣಿಕಯ್ಯ ಶೆಟ್ಟಿ. ಮಣಿಕಯ್ಯ ಅವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಸಫಲಾ ಏಕಾದಶಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು? ಎ. ಮಾರ್ಗಶಿರ ಶುಕ್ಲ ಏಕಾದಶಿ, ಬಿ. ಮಾರ್ಗಶಿರ ಕೃಷ್ಣ ಏಕಾದಶಿ, ಸಿ. ಚೈತ್ರ ಶುಕ್ಲ ಏಕಾದಶಿ, ಡಿ. ಚೈತ್ರ ಕೃಷ್ಣ ಏಕಾದಶಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸಫಲಾ ಏಕಾದಶಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಅನಂತ ಪದ್ಮನಾಭಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನ್ ಇಂದ ಅರಶಿನವನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಅರಶಿನವನ್ನು ಖರೀದಿಸಬಹುದು. ಕೃಷ್ಣಾಯ ವಾಸುದೇವಾಯ ಹರಿಯೇ ಪರಮಾತ್ಮನೇ ಪ್ರಣತಃ ಕ್ಲೇಶನಾಶಾಯ ಗೋವಿಂದ. ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು, ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ಹೇಮಕೂಟ ವಿಮಾನಾಂತಹ ಭ್ರಾಜಮಾನಾಯ ಹಾರಿಣೇ ಶ್ರಿಯಃ ಕಾಂತಾಯ ಕಲ್ಯಾಣ ನಿಧಯೇ ನಿಧಯೇ ಅರ್ತಿನಾಂ ಆನಂದ ಸಿಂಧವೇ ಅನಂತ ಪದ್ಮನಾಭಾಯ ಮಂಗಳಂ. ಹೇಮಕೂಟ ವಿಮಾನಾಂತಹ ಭ್ರಾಜಮಾನಾಯ ಹಾರಿಣೇ ಶ್ರಿಯಃ ಕಾಂತಾಯ ಕಲ್ಯಾಣ ನಿಧಯೇ ನಿಧಯೇ ಅರ್ತಿನಾಂ ಆನಂದ ಸಿಂಧವೇ ಅನಂತ ಪದ್ಮನಾಭಾಯ ಮಂಗಳಂ. ಹೇಮಕೂಟ ವಿಮಾನಾಂತಹ ಭ್ರಾಜಮಾನಾಯ ಹಾರಿಣೇ ಶ್ರಿಯಃ ಕಾಂತಾಯ ಕಲ್ಯಾಣ ನಿಧಯೇ ನಿಧಯೇ ಅರ್ತಿನಾಂ ಆನಂದ ಸಿಂಧವೇ ಅನಂತ ಪದ್ಮನಾಭಾಯ ಮಂಗಳಂ. ಹೇಮಕೂಟ ವಿಮಾನಾಂತಹ ಭ್ರಾಜಮಾನಾಯ ಹಾರಿಣೇ ಶ್ರಿಯಃ ಕಾಂತಾಯ ಕಲ್ಯಾಣ ನಿಧಯೇ ನಿಧಯೇ ಅರ್ತಿನಾಂ ಆನಂದ ಸಿಂಧವೇ ಅನಂತ ಪದ್ಮನಾಭಾಯ ಮಂಗಳಂ. ಹೇಮಕೂಟ ವಿಮಾನಾಂತಹ ಭ್ರಾಜಮಾನಾಯ ಹಾರಿಣೇ ಶ್ರಿಯಃ ಕಾಂತಾಯ ಕಲ್ಯಾಣ ನಿಧಯೇ ನಿಧಯೇ ಅರ್ತಿನಾಂ
आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे
श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्।
हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्
आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्। आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे
श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्
हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम्
आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे श्रियः कान्ताय कल्याणनिधये निधये अर्तिनाम् आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम्